श्रीचिदम्बराष्टकं चित्तजान्तकं चित्स्वरूपिणं चन्द्रमृगधरं चर्मभीकरं चतुर्भासणं चिन्मयं गुरुं भज चिदम्बरं भावनास्थितं दक्षमर्दनं दैवशासनं द्विजहिते रतं दोषभञ्जनं दुःखनाशनं दुरितशासनं भज चिदम्बरं भावनास्थितं बाधपञ्चकं बाहुलशोभितं बोधवरैर्नुतं भस्मभूषितं भावयोस्तुतं बन्धुभिः स्तुतं भज चिदम्बरं भावनास्थितं दीनतत्परं दिव्यवचनदं दीक्षितापदं दिव्यतेजसं दीर्घशोभितं देहतत्त्वदं भज चिदम्बरं भावनास्थितं क्षितितलोद्भवं क्षेमसंभवं क्षीणमानवं क्षिप्रसाद्यवं क्षेमदात्रवं क्षेत्रगौरवं भज चिदम्बरं भावनास्थितं तक्षभूषणं तत्त्वसाक्षिणं यक्षसागणं भिक्षुरूपिणं भस्मपोषणं व्यक्तरूपिणं भज चिदम्बरं भावनास्थितं यस्तु जापिकं चिदम्बराष्टकं पठति नित्यकं पापहं सुखं कठिनतारकं घटकुलाधिकं भज चिदम्बरं भावनास्थितम् इति श्रीचिदम्बराष्टकम्। श्रीचिदम्बराष्टकं चित्तजान्तकं चित्स्वरूपिणं चन्द्रमृगधरं चर्मभीकरं चतुर्भासणं चिन्मयं गुरुं भज चिदम्बरं। म्लेच्छमर्दनं दैवशासनं द्विजहिते रतं दोषभञ्जनं दोषनाशनं दुरितशासनं भज चिदम्बरं भावनास्थितं। बाधपञ्चकं बाहुलशोभितं बोधवरैर्नुतं भस्मभूषितं भावयोस्तुतं बन्धुभिः स्तुतं भज चिदम्बरं भावनास्थितं। दीनतत्परं दिव्यवचनदं दीक्षितापदं दिव्यतेजसं दीर्घशोभितं देहतत्त्वदं भज चिदम्बरं भावनास्थितं। क्षितितलोद्भवं क्षेमसंभवं क्षीणमानवं क्षिप्रसाद्यवं क्षेमदात्रवं क्षेत्रगौरवं भज चिदम्बरं भावनास्थितं। तक्षभूषणं तत्त्वसाक्षिणं यक्षसागणं भिक्षुरूपिणं भस्मपोषणं व्यक्तरूपिणं भज चिदम्बरं भावनास्थितं। यस्तु जापिकं चिदम्बराष्टकं पठति नित्यकं पापहं सुखं कठिनतारकं घटकुलाधिकं भज चिदम्बरं भावनास्थितं। इति श्रीचिदम्बराष्टकम्। श्रीचिदम्बराष्टकम्। चित्तजान्तकं चित्स्वरूपिणं चन्द्रमृगधरं चर्मभीकरं चतुर्भासणं चिन्मयं गुरुं भज चिदम्बरं भावनास्थितं। दक्षमर्दनं दैवशासनं द्विजहिते रतं दोषभञ्जनं दोषनाशनं दुरितशासनं भज चिदम्बरं भावनास्थितं। बाध पञ्चकं बाहुलशोभितं बोधवरैर्नुतं भस्मभूषितं भावयोस्तुतं बन्धुभिः स्तुतं भज चिदम्बरं भावनास्थितं दीनतत्परं दिव्यवचनदं दीक्षितापदं दिव्यतेजसं दीर्घशोभितं देहतत्त्वदं भज चिदम्बरं भावनास्थितं क्षितितलोद्भवं क्षेमसंभवं क्षीणमानवं क्षिप्रसाद्यवं क्षेमदात्रवं क्षेत्रगौरवं भज चिदम्बरं भावनास्थितं तक्षभूषणं तत्त्वसाक्षिणं यक्षसागणं भिक्षुरूपिणं भस्मपोषणं व्यक्तरूपिणं भज चिदम्बरं भावनास्थितं यस्तु जापिकं चिदम्बराष्टकं पठति नित्यकं पापहं सुखं कठिनतारकं घटकुलाधिकं भज चिदम्बरं भावनास्थितम्। इति श्रीचिदम्बराष्टकम्। श्रीचिदम्बराष्टकम्। चित्तजान्तकं चित्स्वरूपिणं चन्द्रमृगधरं चर्मभीकरं चतुर्भाषणं चिन्मयं गुरुं भज चिदम्बरं भावनास्थितं दक्षमर्दनं दैवशासनं द्विजहिते रतं दोषभञ्जनं दुःखनाशनं दुरितशासनं भज चिदम्बरं भावनास्थितं बाधपञ्चकं बाहुलशोभितं बोधवरैर्नुतं भस्मभूषितं भावयोस्तुतं बन्धुभिः स्तुतं भज चिदम्बरं भावनास्थितं। स्थितं दीनतत्परं दिव्यवचनदं दीक्षितापदं दिव्यतेजसं दीर्घशोभितं देहतत्त्वदं भज चिदम्बरं भावनास्थितं क्षितितलोद्भवं क्षेमसंभवं क्षीणमानवं क्षिप्रसाद्यवं क्षेमदात्रवं क्षेत्रगौरवं भज चिदम्बरं भावनास्थितं तक्षभूषणं तत्त्वसाक्षिणं यक्षसागणं भिक्षुरूपिणं भस्मपोषणं व्यक्तरूपिणं भज चिदम्बरं भावनास्थितं यस्तु जापिकं चिदम्बराष्टकं पठति नित्यकं पापहं सुखं कठिनतारकं घटकुलाधिकं भज चिदम्बरं भावनास्थितम् इति श्रीचिदम्बराष्टकम्। श्रीचिदम्बराष्टकम् चित्तजान्तकं चित्स्वरूपिणं चन्द्रमृगधरं चर्मभीकरं चतुर्भासणं चिन्मयं गुरुं भज चिदम्बरं भावनास्थितं दक्षमर्दनं दैवशासनं द्विजहिते रतं दोषभञ्जनं दुःखनाशनं दुरितशासनं भज चिदम्बरं भावनास्थितं बाधपञ्चकं बाहुलशोभितं बोधवरैर्नुतं भस्मभूषितं भावयोस्तुतं बन्धुभिः स्तुतं भज चिदम्बरं भावनास्थितं दीनतत्परं दिव्यवचनदं दीक्षितापदं दिव्यतेजसं दीर्घशोभितं देहतत्त्वदं भज चिदम्बरं। भावनास्थितं क्षितितलोद्भवं क्षेमसंभवं क्षीणमानवं क्षिप्रसाद्यवं क्षेमदात्रवं क्षेत्रगौरवं भज चिदम्बरं भावनास्थितं तक्षभूषणं तत्त्वसाक्षिणं यक्षसागणं भिक्षुरूपिणं भस्मपोषणं व्यक्तरूपिणं भज चिदम्बरं भावनास्थितं यस्तु जापिकं चिदम्बराष्टकं पठति नित्यकं पापहं सुखं कठिनतारकं घटकुलाधिकं भज चिदम्बरं भावनास्थितम् इति श्रीचिदम्बराष्टकम्। श्रीचिदम्बराष्टकम् चित्तजान्तकं चित्स्वरूपिणं चन्द्रमृगधरं चर्मभीकरं चतुर्भासणं चिन्मयं गुरुं भज चिदम्बरं भावनास्थितं दक्षमर्दनं दैवशासनं द्विजहिते रतं दोषभञ्जनं दुःखनाशनं दुरितशासनं भज चिदम्बरं भावनास्थितं बाधपञ्चकं बाहुलशोभितं बोधवरैर्नुतं भस्मभूषितं भावयोस्तुतं बन्धुभिः स्तुतं भज चिदम्बरं भावनास्थितं दीनतत्परं दिव्यवचनदं दीक्षितापदं दिव्यतेजसं दीर्घशोभितं देहतत्त्वदं भज चिदम्बरं भावनास्थितं क्षितितलोद्भवं क्षेमसंभवं क्षीणमानवं क्षिप्रसाद्यवं क्षेमदात्रवं क्षेत्रगौरवं भज चिदम्बरं भावनास्थितं तक्षभूषणं तत्त्वसाक्षिणं यक्षसागणं भिक्षुरूपिणं भस्मपोषणं व्यक्तरूपिणं भज चिदम्बरं भावनास्थितं यस्तु जापिकं चिदम्बराष्टकं पठति नित्यकं पापहं सुखं कठिनतारकं घटकुलाधिकं भज चिदम्बरं भावनास्थितम् इति श्रीचिदम्बराष्टकम्। श्रीचिदम्बराष्टकम् चित्तजान्तकं चित्स्वरूपिणं चन्द्रमृगधरं चर्मभीकरं चतुर्भासणं चिन्मयं गुरुं भज चिदम्बरं भावनास्थितं दक्षमर्दनं दैवशासनं द्विजहिते रतं दोषभञ्जनं दुःखनाशनं दुरितशासनं भज चिदम्बरं भावनास्थितं बाधपञ्चकं बाहुलशोभितं बोधवरैर्नुतं भस्मभूषितं भावयोस्तुतं बन्धुभिः स्तुतं भज चिदम्बरं भावनास्थितं दीनतत्परं दिव्यवचनदं दीक्षितापदं दिव्यतेजसं दीर्घशोभितं देहतत्त्वदं भज चिदम्बरं भावनास्थितं क्षितितलोद्भवं क्षेमसंभवं क्षीणमानवं क्षिप्रसाद्यवं क्षेमदात्रवं क्षेत्रगौरवं भज चिदम्बरं भावनास्थितं तक्षभूषणं तत्त्वसाक्षिणं यक्षसागणं भिक्षुरूपिणं भस्मपोषणं व्यक्तरूपिणं। भज चिदम्बरं भावनास्थितं यस्तु जापिकं चिदम्बराष्टकं पठति नित्यकं पापहं सुखं कठिनतारकं घटकुलाधिकं भज चिदम्बरं भावनास्थितम् इति श्री चिदंबराष्टकम्। पूरा वीडियो देखने के लिए धन्यवाद। यदि चैनल में नए हैं तो चैनल को सब्सक्राइब अवश्य करें, साथ ही बेल आइकन प्रेस करें एवं कमेंट बॉक्स में अपनी राय अवश्य दें। मिलते हैं अगली वीडियो में, तब तक के लिए जय श्री कृष्ण, जय श्री राधे।